गणेशाय नमः रत्नैः कल्पितमासनो हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदा मोदाङ्कितञ्चनं जाती चम्बकबिलवपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यतः सौवर्णेनवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधम् पयोदधियुतं रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रञ्चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतञ्च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिरबहुविधा ह्येतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजाङ्गृहाणप्रभो आत्मा त्वं गिरिजामतिः सहचराः प्राणा शरीरं गृहम् पूजा ते समाधिस्थितिः सञ्चारः पदयोर्प्रदक्षिणविधिस्तोत्राणि सर्वा गिरो यद्यत्कर्म करोमि तत्तदखिलं शम्भोत करचरणकृतं वा कायजं करमजं वा श्रवणनजनजं वा मानसं वापराधं विहितमविहितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो श्रीसाम्ब सदाशिवार्पणमस्तु